नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा कल्याणवर्मणा विरचितात् सारावली नाम ज्योतिषग्रन्थात् अस्य ग्रन्थस्य च 18 अध्यायात् समुद्धृतः 17तमः श्लोकः अहमत्र पठामि। बहुशास्त्रज्ञानपटुः मित्रहितसम्मतो गुरूणां च धर्मपरः कारुणिकः सूर्यासितशुक्रबुध जीवैः। अतः श्लोकस्य सारांशः अहं वदामि, भवन्तः शृण्वन्तु। सः बहुशास्त्रज्ञानपटुः भवति, सः बहूनां शास्त्राणां ज्ञाने पटुः भवति, निष्णातः भवति, समर्थः भवति इत्यर्थः। सः बहुशास्त्रवित् भवति इत्यर्थः वाच्यार्थः। पुनः सः मित्रहितः भवति, मित्रैः मित्राणां वा हितः, मित्राणां हितकारी भवति, तेषां हितार्थमेव सः स्वस्य जीवितं नयति इत्यर्थः। पुनः सः गुरूणां सम्मतः भवति, सः गुरुजनैः अङ्गीकृतः भवति इत्यर्थः। पुनः सः धर्मपरः भवति, धर्मं परं यस्य सः धर्मपरः, सः धार्मिकः भवति, अस्य धार्मिकत्वं विद्यते इत्यर्थः। पुनः सः कारुणिकः भवति, सः कारुण्यवान् भवति इति अर्थः। अत्र सुयोगः एव। अत्र पञ्चग्रह योगे आगताः ग्रहाः के भवन्ति? 2 पापग्रहौ 3 शुभग्रहाश्च भवन्ति। अत्र शुभग्रहेषु बुधः गुरुः शुक्रश्च आगच्छन्ति, पापग्रहेषु सूर्यः सूर्यपुत्रः शनिश्च। अतः अस्मिन् सुयोगे जातः पुमान् अनुगृहीतः भवति च। धन्यवादः।